ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वाविंशतितमश्लोकतः एकवारम् उच्चारणं कुर्मः। उपेक्ष्य नाम रूपे द्वे उपेक्षनामरूपे द्वे सच्चिदानन्द तत्परः सच्चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् समाधिं सर्वदा कुर्यात् हृदये वाथवा बहिः हृदयेवाथवाबहिः सविकल्पो निर्विकल्पः सविकल्पो निर्विकल्पः समाधिर्द्विविधो हृदि समाधिर्द्विविधो हृदि दृश्य शब्दानुभेदेन दृश्यशब्दानुभेदेन सविकल्पः पुनर्द्विधा सविकल्पः पुनर्द्विधा कामाद्याश्चित्तगा दृश्याः कामाद्यास्तितगादृश्याः तत्साक्षित्वेन चेतनम् तत्साक्षित्वेन ध्यायेत् दृश्यानुविद्धोऽयम् ध्यायेदृश्यानुविद्धोऽयम् समाधिः सविकल्पकः समाधिर्विकल्पकः असङ्गः सच्चिदानन्दः असङ्गसच्चिदानन्दः स्वप्रभो द्वैतवर्जितः स्वप्रभोद्वैतवर्जितः अस्मीति शब्दविद्धोऽयम् अस्मीति शब्दविद्धोऽयम् समाधिः सविकल्पकः समाधिर्विकल्पकः स्वानुभूतिरसावेशात् स्वानुभूतिरसावेशात्
दृश्यशब्दावुपेक्ष्य तु दृश्यशब्दानुपेक्षितुः निर्विकल्पः समाधिः स्यात् निर्विकल्पसमाधिः स्यात् निवातस्थितदीपवत् निवातस्थितदीपवत् हृदीव बाह्यदेशेऽपि हृदि बाह्यदेशेऽपि यस्मिन् कस्मिंश्च वस्तुनि यस्मिन् कस्मिंश्च वस्तुनि समाधिराद्य सन्मात्रात् समाधिराज्यसन्मात्रात् नामरूपपृथक्कृतिः नामरूपपृथक्कृतिः अखण्डैकरसं वस्तु अखण्डैकरसं वस्तु सच्चिदानन्दलक्षणम् सच्चिदानन्दलक्षणम् इत्यविच्छिन्नचिन्त्येयम् इत्यविचिन्त्येयम् समाधिर्मध्यमो भवेत् समाधिर्मध्यमो भवेत् तब्धीभावो रसास्वादात् स्तब्धीभावो रसास्वादात् तृतीयः पूर्ववन्मतः तृतीयपूर्ववन्मतः एतैः समाधिभिः षड्भिर् नयेत् कालं निरन्तरम् एवं षड्भिः समाधयः अत्र उक्ताः। इत्युक्ते कामाद्याश्चित्तगादृश्याः इत्यस्मात् श्लोकादारभ्य षट् समाधीनां वर्णनम् अत्र कृतम्। कामाद्याश्चित्तगादृश्याः इति हृद्गत् दृश्यानुविद्ध सविकल्पः समाधिः, असंगः सच्चिदानन्दः इत्यनेन हृद्गत् शब्दानुविद्ध सविकल्पः समाधिः उक्तः, स्वानुभूतिरसावेशात् इत्यनेन हृदगत निर्विकल्पक समाधि उक्तः। पुनः यथा हृदये तथैव बहिः इति कृत्वा हृदि व बाह्यदेशेऽपि इत्यनेन श्लोकेन बाह्यगत दृश्यानुविद्य सविकल्पकः समाधि उक्तः। अखण्डैकरसं वस्तु इत्यनेन बाह्यगत शब्दानुविद्य सविकल्पः समाधि उक्तः। स्तब्धी भावो रसास्वादादित्यनेन बाह्यगत निर्विकल्पः समाधि निर्दिष्टः। एवं एतैः श्लोकैः समाधि निरूपणं कृतम्। आहत्य अत्र मूलं किमस्ति? हृदये वा बहिः वा इति मूलं नास्ति। शब्दानुविद्धो वा दृश्यानुविद्धो वा इत्यपि मूलं नास्ति। मूलं तु अस्ति निर्विकल्पकत्वम्, अर्थात समाधिः निर्विकल्पकत्वं यदा प्राप्नोति, समाधौ यदा अवस्था, समाधेः अवस्था एव समाधि अवस्था, समाधौ यदा अवस्था निर्विकल्पक रूपं प्राप्नोति सा एव समाधेः मूलमस्ति। परन्तु अस्माकं पुरतः एवं साक्षात् निर्विकल्पक अवस्थां प्राप्तुं तादृशः मार्गः नास्ति। यतो हि वयं जगति स्मः, अनन्तकोटि अथवा संख्यां सूचयितुं न शक्नुमः तावन्ति जन्मानि अभवन्। सर्वजन्मनां संस्काराः सन्ति, तादात्म्यं तथा अस्ति।
आत्मनः विषये विचारं कर्तुम् अपि मनः न प्रभवति, बुद्धिः न प्रभवति। एवं यदा जगतः एव व्यवहाराः विषयाः सन्ति तदा पुरतः यत् विद्यमानमस्ति तत् दृष्ट्वा तत् गृहीत्वा अग्रे आरोहणं करणीयं भवति। एवं चेत् जगतः व्यवहारान् गृहीत्वा एव अस्माकं स्वरूपं प्रति तत्प्राप्तये प्रयासः अस्ति। अतः प्रयासस्य मार्गः कुतः आरभ्यते? इतः एव, जगतः एव आरभ्यते। जगतः विषयाः अस्माकं पुरतः कथम् आगच्छन्ति? दृश्यरूपेण आगच्छन्ति। अतः प्रथमं दृश्यमिति अभवत्। पुनः जगतः विषयः इत्युक्ते तस्य विवेकः कृतः, विवेचनं कृतं, तत् किम् इति। अन्ततो गत्वा किं प्राप्तं? माया कार्यमेव, नान्यत् किमपि किमपि इति। अतः जगतः मिथ्यात्वं शास्त्रद्वारा अस्माभिः ज्ञातम्, तर्कद्वारा अस्माभिः संशय निराकरणं कृतम्। इदानीं चिन्तनेन, ध्यानेन, चिन्तनेन इत्युक्ते ध्यानेन, ध्येय चिन्तायां धातुः अस्ति। चिन्तनेन, ध्यानेन, विचारेण ये विपर्ययाः सन्ति, विपरीत संस्काराः सन्ति, नाहं देहः इति ज्ञानं, परन्तु सदा सर्वदा देहयुक्तः अहम् इति प्रतीतिः। अयं संस्कारः मूलं यदस्ति तस्मात् विपरीतम्, अतः विपर्ययः। एवमेव सर्वविषयेषु सर्वत्र वारं वारम् अस्माभिः उच्यते, देहमधिकृत्य अधिकः व्यवहारः अस्ति, पुनः इन्द्रियाणि अधिकृत्य अपि व्यवहाराः सन्ति, तथैव बुद्धिमधिकृत्य अपि व्यवहाराः सन्ति। एवं एतत् सर्वं यत् तादात्म्यं विद्यते, तत् तादात्म्यं किं दर्शयति? आत्मनः विपरीतं किमपि अन्यत् दर्शयति। इत्युक्ते तन्नाहम् आत्मा, तत् न अहम् इति। पुनः तस्मिन् आत्मबुद्धिः अस्ति। अतः प्रथमः विवेकः यदा अभवत् जगतः विषये, जगतः पदार्थानां विषये, अनन्तरं देहादिकमपि सर्वं जगत् एव, मायायाः कार्यमेव। अतः अहम् इति अधिकृत्य मम देहपर्यन्तं, पुनः एतस्मात् भिन्नं सर्वं बहिः इति। एवं कृतं चेत् बहिः तेषां विषये चिन्तनं यदा क्रियते तदा तस्य प्रक्रियायाः दृष्ट्या अस्ति भाति प्रियं रूपम् इत्यादि यथा सूचितं तदनुसारम्, अथवा अध्यारोप अपवाद प्रक्रिया, कथम एकैकम् आत्मनि आरोपितं, पुनः एतद् न आत्मा इति अपवादः। एवं बहुविध प्रक्रिया द्वारा बाह्य विषयाणाम् अपवादः क्रियते। देहः अपि बाह्यः एव, यतो हि देहः अपि मम कृते दृश्यमस्ति, इन्द्रियाणि अपि दृश्यम्। यथा पुरतः विद्यमानं यत्किमपि वस्तु अस्ति मम कृते दृश्यम्, तथैव देहः अपि मम कृते दृश्यम्। अन्ततो गत्वा देहादयः अपि दृश्यमेव। दृश्यं चेत् तेषां सर्वेषां दृश्याणाम् अहं द्रष्टास्मि।
अतः इदानीम् अहम् इति अहं प्रत्ययः एषः यः अस्ति अहं प्रत्यय इत्युक्ते अहमिति बोधः तस्मिन् विषये विचारः करणीयः भवति तत्र वारं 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 विपरीतभावना आगच्छति इत्युक्ते दृश्यं यः पश्यति द्रष्टा साक्षी तत्र इदानीं ये विपरीतबोधाः सन्ति ते यदा यदा आगच्छन्ति ध्यानावस्थायां तदा तदा सम्बुद्ध्य सम्बोधनं कृत्वा नाहं देहः इति नाहं मनः इति नाहमिन्द्रियाणि इति अर्थात नेति नेति न इति अयं न आत्मा इति यथा विवेकः कृतः आसीत् तथैव नाहं देहः इति अपि विवेकः करणीयः एवं नेति नेति इति विवेकद्वारा दृश्यं सर्वम् अस्माभिः अपलापितम् इत्युक्ते दूरीकृतं तथैव नाहं देहः नाहं मनः इत्यादि द्वारा अत्रापि अपलापः अस्ति देहेन्द्रियाणां पुनः आत्मस्वरूपं प्रति पूर्णोऽहं नित्योऽहं शुद्धोऽहम् इति निरन्तरं स्थितिः ध्यानम् एवमेषा प्रक्रिया अस्ति एतेन प्रकारेण अस्माभिः नेत्रे निमील्य अथवा नेत्रे उद्घाट्य निरन्तरम् एतस्यां स्थितौ भाव्यं भवति एतदेवस्ति ध्यानम् इत्युक्ते सर्वविषयाणां तत्र यदा अपवादः क्रियते अपलापः क्रियते अन्ततो गत्वा केवलम् अहं चैतन्यमात्रमिति तदेव ब्रह्म एतदर्थमेव श्रुतिषु उच्यते तत्त्वमसि इति अहं ब्रह्मास्मि इति प्रज्ञानं ब्रह्म इति वाक्यैः एतदेव सूच्यते एतदेव कार्यं निरन्तरं करणीयं भवति यदा एतत् प्रतिदिनं निरन्तरं कुर्मः तदा अस्माकम् अभ्यासः भविष्यति अभ्यासः भविष्यति इत्युक्ते अभ्यासः इत्युक्ते किम् वयं कदाचित् क्षौरक्रियाय इत्युक्ते केशकर्तनार्थम् आपणं गच्छामः नापितः भवति उत यथा ब्यूटी पार्लर इत्यादि गम्यते तत्र नापितः भवति तस्य हस्ते कर्तरी भवति कर्तरी हस्ते कर्तरी आगता चेत् निरन्तरं कदाचित् एकवारं क्लिक् करोति अनन्तरं बहुवारं टिक् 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 करोति एकवारं क्लिक् करोति पुनः एकवारं कर्तितं तत् किमस्ति तस्य कर्तनस्य अभ्यासः अस्ति तथा अभ्यासः जातः अस्ति कदाचित् कोऽपि नास्ति हस्ते कर्तरी आगता चेत् तथैव भविष्यति एतस्य कथनम् इत्युक्ते अभ्यासः एवं भवति एतादृशः अभ्यासः यदा अस्माकम् आत्म अनात्म चिन्तने भवति चेत् पुरतः किमपि आगच्छति चेत् अनुक्षणं वयं विचारं कुर्मः किमेतत् वेदांत प्रक्रियायाम् एषापि एका प्रक्रिया अस्ति यथा वयं यदा यत्किमपि पश्यामः इत्युक्ते अस्माकम् अंतःकरणवृत्ति चक्षुमाध्यमेन बाह्यदेशे विद्यमानं पदार्थं वस्तु व्याप्नोति यदा बाह्यदेशे विद्यमानं वस्तु व्याप्नोति वस्तु पूर्वमपि आसीत् परन्तु तदानीं न दृश्यते स्म वस्तु दर्शनं कदा भवति यदा अंतःकरणवृत्तिः चक्षुद्वारा चक्षुमाध्यमेन तद्देशं व्याप्नोति
तदा तस्मिन् देशे विद्यमानं वस्तु प्रकाशते। विद्यमानं वस्तु कथं प्रकाशते, किमर्थं न प्रकाशते इति द्वयमपि चिन्तनीयम्। यतोहि मलिनपदार्थः अस्ति इत्युक्ते शुद्धपदार्थः भवति सत्त्वगुणम् इति। सत्त्वगुणं विहाय अन्यद् यदस्ति तत्सर्वं मलिनं। यतोहि तस्मिन् तेषु रजस् अथवा तमस् एतेषां प्रवेशः अस्ति। तत्रापि मूलं यदि पश्यामः, पुनः एतद् यत् स्थूलं यत् पश्यामः, तर्हि सूक्ष्मं स्थूलं च द्वयोः मध्ये भेदः अस्ति। परन्तु सूक्ष्मम् एव तत् तत्त्वम् इत्युक्ते पंचभूतानि एतानि मूलतः सूक्ष्मरूपेण सन्ति। तानि एव पंचभूतानि यदा मिश्रणं प्राप्नुवन्ति तदा स्थूलानि भवन्ति। यदा स्थूलानि भवन्ति, मिश्रणं प्राप्नुवन्ति, तदा तदेव उच्यते मलिनद्रव्यं, मलिनपदार्थः इत्युक्ते तत् दृष्टिपथ तत् सदा सर्वदा बोधार्थं न भवति। परं यदा दृष्टिः तत्र गच्छति तदा तस्य बोधः भवति। अत्र शास्त्रीय प्रक्रियायाम् एवम् उच्यते, तत्र यत्र अयं पदार्थः अस्ति तत्रापि ब्रह्म परमात्मा अस्ति वा नास्ति? अस्ति। पुनः तत्र विद्यमानं वस्तु तत् कदा दृश्यते? यदा अस्माकम् अन्तःकरणं यदस्ति तत् शुद्धमस्ति, इत्युक्ते शुद्धकार्यमस्ति। अन्तःकरणस्य उत्पत्तिः सत्त्वगुणेभ्यः खलु। अतः सत्त्वगुणकार्यं, तस्मात् अन्तःकरणं शुद्धम्। अतः अन्तःकरणं परन्तु अस्ति जडम्। अन्तःकरणं स्वयं कार्यं कर्तुं न शक्नोति, चैतन्यम् आवश्यकम्। चैतन्येन सह अन्तःकरणं वर्तते एव। अतः चैतन्यं तु सर्वत्र अस्ति। तदर्थम् अन्तःकरणस्य वृत्तिः यत्र कुत्रापि गच्छति तत्र चैतन्यं वर्तते एव। अतः चैतन्येन कुत्रापि गमनागमनं करणीयं नास्ति। चैतन्यं तु सर्वत्र अस्ति। गमनागमनं केन करणीयं? वृत्त्या। अतः अन्तःकरणस्य वृत्ति यदा गमनागमनं करोति तदा चैतन्ये आरूढ़ा सती एव गच्छति। अतः चैतन्यारूढ़ा वृत्ति इति उच्यते। पुनः चैतन्ये आरूढ़ा वृत्तिः यत्र गच्छति विषय देशं प्रति, तत्रापि चैतन्यम् अस्ति। तत्रापि चैतन्यम् अस्ति। तत्र तस्मिन् चैतन्ये एकस्मिन् भागे अयं पदार्थः अस्ति। अतः अयं पदार्थः तत्र चैतन्यं यत्र अस्ति तस्मिन् चैतन्ये एकं लघु स्थानं निश्चितं करोति। तत् लघु स्थानं यत्र निश्चितं करोति तत्र चैतन्यं तस्मात् पदार्थात् अवच्छिन्नम् इति उच्यते। अवच्छिन्नं यथा घटः। घटः अस्ति। घटः यस्मिन् आकाशे भवति तत्र आकाशः घटस्य अन्तः अपि अस्ति, घटस्य बहिः अपि अस्ति। परन्तु यत्र घटः अस्ति तत्र घटावच्छिन्नः आकाशः, इत्युक्ते तावत् स्थानं सः घटः छिन्नं करोति। अतः तेन अवच्छिन्नः आकाशः इति। तथैव तेन पदार्थेन अवच्छिन्नं चैतन्यम्। अन्ततो गत्वा अवच्छिन्नं चैतन्यं तत्र एव यदा चैतन्यारूढ़ा वृत्तिः व्याप्नोति तदा तस्मिन्नेव स्थाने तस्मात् चैतन्यादेव, तच्चैतन्यमेव, तस्मात् चैतन्यादेव
वृत्त्या इत्युक्ते तत्र तस्मिन् चैतन्ये विद्यमानः यः घटः पदार्थः तस्य मालिन्यं दूरं गच्छति। चैतन्यम् एव तत्र प्रकाशते घटरूपेण। अतः तस्य पदार्थस्य घटस्य तत्र बोधः भवति। आहत्य घटः किमस्ति? घटः तु मायायाः कार्यमेव अस्ति, मिथ्या एव अस्ति, तद् दृश्यते। अन्ततो गत्वा किं दृष्टं? चैतन्यम्। वृत्त्या अपि अन्ततो गत्वा किं दृष्टं? चैतन्यं। तदेव चैतन्यं घटरूपेण दृष्टं, परन्तु घटः तु मिथ्या अस्ति। घटः वास्तविकं तु नास्ति एव। घटस्य वास्तविकता तावती एव अस्ति यावत् तत् एवं प्रकारेण दृश्यते, विचारेण न तिष्ठति, यथा रज्जुसर्पः तद्वत्। अतः चैतन्यं यत् दृष्टम् अन्ततो गत्वा घटः यः दृष्टः, पटः दृष्टः, कूपी दृष्टा, यत् किमपि दृष्टम् अथवा जगति वृक्षादयः ये केऽपि पुरतः आगच्छन्ति तत्सर्वमपि परमात्मनि एव, तत्र एव सन्ति। परमात्मा एव तद्रूपेण भासते। यथा रज्जुः एव सर्परूपेण भासते, परमात्मा एव तद्रूपेण भासते। अन्ततो गत्वा परमात्मा अस्ति। इदानीम् एकैकं पदार्थं यदा पश्यामः तदा अवच्छिन्न चैतन्यं भवति इति। इत्युक्ते घटः दृष्टः चेत् घटावच्छिन्नं चैतन्यम्, पटः दृष्टः चेत् पटावच्छिन्नं चैतन्यम्, गृहं दृष्टं चेत् गृहावच्छिन्नं चैतन्यम्। अर्थात् गृहं यदृश्यते तद्वस्तुतया तादृशं किमपि नास्ति, यत् किमपि अस्ति तत् चैतन्यमेव इति तात्पर्यम्। मम एतस्य जीवनस्य अनुभूतिः अस्ति। परमपूज्याः काशिकानन्द स्वामिनः आसन्, काशिकानन्द सरस्वती स्वामिनः। इदानीं ते न सन्ति। कतिचन वर्षपूर्वं तेषां देहत्यागः अभवत्। वृद्धावस्थायां बहु किमपि स्मरणे तेषां न भवति स्म। कदाचित् ते व्याख्यानार्थं तान् आह्वयामः, आगच्छन्ति, विषयः आरब्धः, अनन्तरं तस्मिन् विषये वदन्ति, निमेषत्रयस्य अनन्तरं पुनः तदेव आगच्छति। इत्युक्ते तस्य विषयस्य रिपिटेशन् भवति स्म। द्वितीये दिने पुनः तदेव, यतोहि तेषां विस्मृतिः क्षणमेव शीघ्रमेव विस्मृतिः भवति स्म। एवं बाह्यम् एतत् सर्वं किमपि न स्मर्यते स्म। परन्तु यदा कदापि दृष्टिः भवति, यदा प्रकोष्ठं गच्छन्ति, प्रकोष्ठं गत्वा एकः चषकः दृष्टः, अनुक्षणं चषकावच्छिन्नं चैतन्यम् इति मुखतः आगच्छति स्म। अहं सेवायाम् आसम्, अहं शृणोमि। पुष्पं दृष्टं पुष्पावच्छिन्नं चैतन्यम्। तत्र पाटलपुष्पं दर्शनं, पाटलावत् अथवा पाटलपुष्पावच्छिन्नं चैतन्यम्। जलं दृष्टं जलावच्च पातुं जलं जलावच्छिन्नं चैतन्यम्। निरन्तरं किमपि आगच्छति स्म। अर्थात् जलं दृश्यते, परन्तु किमस्ति? जलावच्छिन्नं चैतन्यमेव अस्ति इति। एतदेव अस्ति ईशावास्यमिदं सर्वं यत्किञ्च। अर्थात् एवमेव ईशदृष्टिः करणीया भवति पदार्थेषु। किमपि एतत् सर्वं किम् अभवत्? दृश्यं। दृश्येषु इत्युक्ते दृश्येषु यत् किमपि अस्ति तत्सर्वं ब्रह्म परमात्मा एव इति दृष्टिः अभवत्। परन्तु तत्सर्वं दृश्यं, तस्य अहं द्रष्टा। तर्हि अहं द्रष्टा इत्युक्ते एकः ब्रह्म परमात्मा, अपरः एकः अहम् इति चेत् न सत्यम् एतत्। अतः तद्विषये विचारः करणीयः भवति। अहम् इत्युक्ते कः? अन्ततो गत्वा वयं बहुवारं चर्चितवन्तः। तस्य अर्थः अभवत् अहमपि ब्रह्म चैतन्यमेव इति। एतदेव अस्ति परमात्म चैतन्यं ब्रह्म चैतन्यं तथा च आत्म चैतन्यम्। आत्म चैतन्यं परमात्म चैतन्यं द्वयोः ऐक्यमेव अस्ति, ऐक्यबोधः। अस्माकं
वेदाः मंत्राः उपनिषद इत्यादि सर्वेपि ग्रंथाः अथवा सर्वाः विद्याः एतदेव बोधयितुं प्रयतन्ते तेषाम् एतदेव कार्यमस्ति इत्युक्ते जीव ईश्वरयोः ऐक्यं दर्शयितुं तदेकमेव इति एतदेव अत्र मूलम् अत्र यत्किमपि दृश्यरूपेण प्राप्तं तत्सर्वं सगुणम् तस्य द्रष्टारूपेण यः कोऽपि अस्ति सः अपि सगुणः एव इदानीं दृश्यस्य सर्वम् अपलापनं कृतं चैतन्यमात्रम् यः द्रष्टा अस्ति तत्र द्रष्टृत्वम् इत्यादिकं यदस्ति तस्यापि अपलापं कृतं चैतन्यमात्रम् अन्ततो गत्वा अहं कः इति अनन्तरं किमपि चिन्तनीयमपि न भवति अहम् इति परन्तु एतदर्थम् अभ्यासस्य आवश्यकता भवति अतः यदा यदा समयं निष्कास्य उपविशामः तदा एतत् सर्वम् एवं प्रकारेण आगमिष्यन्ति आदौ एवं भवितुमर्हति यत् वयं केवलं दृश्यविषयान् अधिकृत्य विचारं कुर्मः कदाचित् एकस्मिन् दिने उपविश्य केवलं द्रष्टा तस्मिन् विषये विचारं कुर्मः स्वरूपविषये अतः द्रष्टा च दृश्यं च इत्यनयोः विचारः बाह्यदेशम् अधिकृत्य कुर्मः अथवा अन्तः अपि दृश्याः आगच्छन्ति गच्छन्ति तस्मिन् विषये विचारं कुर्मः आहत्य एते सर्वेपि विचाराः मिथ्या पदार्थेभ्यः चैतन्यं ब्रह्म यत् नित्यं सत्यं वस्तु अस्ति तत्र एव एतद्ध्यानं चिन्तनं नयति इत्युक्ते मिथ्याभ्यः सगुणं प्रति अस्माकम् आगमनं भवति पुनः सगुणात् मूलरूपं प्रति निर्गुणं प्रति आगमनं भवति अतः वास्तविकतया पश्यामः चेत् निर्विकल्प प्राप्तिः एव इति अतः ध्यानस्य मूलं किम् अभवत् निर्विकल्पकम् इति निर्विकल्पकः समाधिः समाधि इति पुल्लिङ्गे चेत् निर्विकल्पकः समाधितो निर्विकल्पकम् इति प्राप्तिः अस्ति परन्तु निर्विकल्पकं साक्षात् प्राप्तुं न शक्यते यतोहि मया इदानीं वर्णनं कृतम् एषा स्थितिः अस्ति अतः किं करणीयम् अभवत् सविकल्पकः अर्थात विकल्पम् अधिकृत्य विकल्पं स्वीकृत्य विकल्पानां निष्कासनम् आदौ क्रियते एवं एतेन माध्यमेन प्रकारेण गच्छामः चेत् निश्चयेन एकस्मिन् दिने वयम् आत्मस्वरूपावस्थानं प्राप्तुं शक्नुमः अन्यथा ध्यानार्थं पैकेज बहूनि सन्ति बहूनां कथनमस्ति अहं कुण्डलिनी जागरणं कारयामि अहम् एतत् कारयामि अहं तत् कारयामि किमपि किमपि कृत्वा वदन्ति कुण्डलिनी जागृता भवति वयमपि किञ्चित् तेषां कथनं संस्कृत्य कुण्डलिनी जागृता इति चिन्तयामः चिन्तयितुं शक्नुमः परन्तु वास्तविकतया तु किञ्चित् सर्वं भिन्नमेव अस्ति एतदेवं सहजं नास्ति सरलं नास्ति एकाग्रता मनसि स्वच्छता शुद्धता एतत् सर्वम् आवश्यकं भवति कुण्डलिनी जागरणाय अपि यद्यपि कुण्डलिनी जागरणमपि जगदन्तर्गतमेव अस्ति मूलं तु आत्मनः स्वरूपप्राप्तिरेव परन्तु तत् तात्पर्यम् एतदेव अस्ति बहुविध पैकेजेस् सन्ति ध्यानविषये परन्तु ध्यानं किं कुत्र मूलं किमिति अत्र यत् शास्त्रदृष्ट्या वर्णितम् एतद् ध्यानं
वेदांतिक ध्यानमिति उच्यते। कदाचित् समयः भविष्यति चेत् वयं ध्यानविषये अपि समयं निष्कासयिष्यामः। आहत्य इदानीं समाधिषु पश्यामः चेत् मूलतः मूलमस्ति निर्विकल्पकः समाधिः, परन्तु तदर्थं सविकल्पकस्य आशयः स्वीकरणीयः भवति। इदानीं सविकल्पकसमाधिं पश्यामः चेत् द्विधा भवति। हृदगत अर्थात हृदयदेशे पुनः बाह्यदेशे। हृदयदेशे एषः अयं यः समाधिः अस्ति सः समाधिः पुनः द्विधा भवति। दृश्यानुविद्धः शब्दानुविद्धः इति कृत्वा। एवमेव बाह्यगत समाधिः अस्ति तदपि दृश्यानुविद्धः शब्दानुविद्धः इति। एवं सविकल्पक समाधिः। इदानीं निर्विकल्पक समाधिः अस्ति। सविकल्पक समाधि अनन्तरं निर्विकल्पकं प्रति यदा गच्छामः तदा निर्विकल्पक समाधौ अपि हृदगत निर्विकल्पकत्वं बाह्यगत निर्विकल्पकत्वम् एतद्द्वयमपि विवेकद्वारा यदा वयम् एतेन सोपानेन अग्रे गच्छामः तर्हि अन्ततो गत्वा निर्विकल्पकत्वं मात्रमेव निर्विकल्पकम् एव केवलम् इति। तदेव अस्ति मूलसमाधिः। तत्रैव स्थितिः भवति यत्र केऽपि विकल्पाः न भवन्ति। अत्र शास्त्रेषु केऽपि विकल्पाः न भविष्यन्ति इति मनसि वृत्तिः इति विकल्पः। मनसि वृत्तिः वृत्तयः सन्ति भिन्न भिन्न वृत्तयः इति विकल्पाः। अतः मनसि कापि वृत्तिः न भवतु। एवं प्रकारेणपि शास्त्रेषु ध्यानं कारयन्ति तदपि ध्यानमेव अस्ति। अतः मनसि कोऽपि विचारः न भवतु, कोऽपि विचारः मास्तु, न विचारयतु इति। परन्तु न विचारयतु इति केवलं पर्याप्तं नास्ति। तस् केवलं मनः न विचारयति चेत् किं करिष्यति? शयनं करिष्यति। शयनं समाधिः नास्ति। अतः बहवः निद्रार्थं यदा गच्छन्ति तदा किं वदन्ति? इदानीम् अहं समाधिं गच्छामि, अर्थात् निद्रां कर्तुं गच्छामि। निद्रायां मनसि केऽपि विकल्पाः न सन्ति, वृत्तयः न सन्ति। यदा सर्वथा वृत्तीनाम् अभावः अस्ति तदा निद्रा एव अस्ति। अत्र समाधौ निद्रा नास्ति इति भेदः अस्ति। समाधौ निद्रा नास्ति परन्तु वृत्तयः अपि न सन्ति। एवं चेत् कुत्र समाधि भवेत्? वृत्तयः न सन्ति निद्रा भविष्यति। समाधि कथं भवेत्? अतः आत्मस्वरूपं तत्र समाधौ इत्युक्ते आत्मत्वेन तत्र स्थितिः भवति। तदा अहम् इति एतदत्र भिन्न भिन्न वृत्तयः ये आसन् तस्मिन् स्थाने अहमेव इति। अतः उच्यते अहमाकार वृत्ति। तदेव अस्ति ब्रह्माकार वृत्ति। सा एका वृत्तिः तिष्ठति। अन्ततो गत्वा सा वृत्तिरपि लयं प्राप्नोति। तदा अहमेव तिष्ठामि। परन्तु तदर्थं क्रिया नास्ति, शब्दः नास्ति। अतः निर्विकल्पकावस्था एव अस्ति। अत्र निर्विकल्पकावस्था सुषुप्तिरपि निर्विकल्पकमेव अस्ति। परन्तु समाधौ सुषुप्तिः नास्ति, निद्रा नास्ति, वृत्तयः अपि न सन्ति, परन्तु अहम् इति तत्र एवं स्थिति केवलं। पुनः अहम् इत्यस्य स्मरणस्य आवश्यकता न भवति। नाहं देहः इति तत्र वक्तव्यं न भवति। तत्र देहः स्वयमेव न तिष्ठति। न तिष्ठति इत्युक्ते इदानीं वयं ध्यानार्थम् उपविशामः, चिन्मयमुद्रां संस्थाप्य अनन्तरं मरणं प्राप्नुमः इति। देहः न भवति इत्युक्ते मरणं प्राप्तमिति न। देहभानं नास्ति, देहः देहत्वेन नास्ति।
जगत् अस्ति, सर्वमपि अस्ति, तस्मिन् जगति अहम् इति तादात्म्यं नास्ति। मम इति मम, अहम् इति मम, अहम् इत्युक्ते मम इति तादात्म्यं नास्ति। एवम् एषः समाधिः अस्माभिः अत्र दृष्टः। इदानीम् अस्माकम् एषा अवस्था प्राप्ता, वयम् एवमेव चिन्तयन्तः स्मः। अन्ततो गत्वा तस्य कः परिणामः भवति अग्रे श्लोकद्वारा सूचयति। श्लोकं पश्यामः अग्रिमम्। देहाभिमाने गलिते देहाभिमाने गलिते विज्ञाते परमात्मनि विज्ञाते परमात्मनि यत्र यत्र मनो याति यत्र यत्र मनो याति तत्र तत्र समाधयः। तत्र तत्र समाधयः। देहाभिमाने गलिते विज्ञाते विज्ञाते परमात्मने परमात्मनि यत्र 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 मनो याति तत्र तत्र समाधयः। तत्र प्रतिपदं स्वतन्त्रमेव अस्ति, पदच्छेदस्य आवश्यकता एव नास्ति। अन्वयक्रमं पश्यामः। देहाभिमाने गलिते परमात्मनि विज्ञाते सति यत्र यत्र मनः याति तत्र तत्र समाधयः इति अन्वयापि साक्षादेव अस्ति। इदानीम् एतस्मिन् श्लोके जीवन मुक्त्यावस्था वर्ण्यते। जीवन मुक्तिः, जीवन मुक्तिः इत्युक्ते देहे स्थित्वा जीवन सन् सः मुक्तः इत्युक्ते तस्य संसारबन्धनं सर्वं निर्गतमिति। अतः मुक्तं विचरति इति जीवन मुक्तिः। अन्ततो गत्वा यदा देह रूप प्रारब्धस्य समाप्तिः भवति, देहः पतति। यदा देहः पतति अनन्तरं पुनः तस्य निरभिमान कारणात् आत्मज्ञानात् संचित कर्माणि सर्वाणि तस्य इदानीं समाप्तानि इव भवन्ति। समाप्तानि इव भवन्ति इत्युक्ते पुनः जन्म नास्ति। अतः देह रूपेण प्रारब्धं किमपि नास्ति। जन्म चेत् देहः प्राप्यते, देह एव प्रारब्धः इत्युक्ते कदा जन्म कदा मृत्यु कदा पर्यन्तं स्थितिः, तदर्थं मध्ये किं किं भोक्तव्यं तत्सर्वं तस्य संग्रह रूपमेव अस्ति। अतः प्रारब्धः नास्ति इत्युक्ते अस्ति चेतपि, तानि कर्माणि सन्ति चेतपि देहः नास्ति इत्युक्ते एड्रेस् नास्ति। विदौट् एड्रेस् कुत्र गच्छति? तदर्थमेव उच्यते तस्य आत्मनः ज्ञानानन्तरं पुनः देह प्राप्तिः यदा न भवति, अतः तानि कर्माणि तस्य उपरि प्रभावं जनयितुं न शक्नुवन्ति। अतः तानि कर्माणि कीदृशानि जातानि? भस्मीभूतानि इव जातानि। अतः उच्यते ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते इति। तत्र एवं नास्ति। इदानीम् अहम् आत्मसाक्षात्कारं कृतवान्, अतः इदानीम् अहं किं करिष्यामि? एकं लाइटर स्वीकृत्य मम कर्माणि यानि स्थापितानि सन्ति एफडी इव, यथा जनाः एफडी स्थापयन्ति खलु, तदा स्वीकृत्य लाइटर कृत्वा ज्वालयामि। अहं किमर्थं ज्वालयामि? तर्हि कः ज्वालयेत्? भाग्यविधाता ब्रह्मा। तदा ब्रह्माजी किं करोति? ओ एतस्य समाप्तं, ज्वालयति।
अतः आदिशति ज्वालयतु गत्वा, एवं किमपि तत्र कल्पना नास्ति। एतादृशी कल्पना तत्र करणीया अपि न भवति। इत्युक्ते तानि कर्माणि यदा जगत् एव मिथ्या अस्ति, जगतः जातानि कर्माणि अपि मिथ्या अस्ति, तत्र संचित कर्माणि अपि मिथ्या एव अस्ति। परन्तु वयम् अत्र तादात्म्यं प्राप्य सर्वम् अनुभवामः, व्यवहरामः, अतः एतत् सर्वं जायते इति मूलबोधः अस्ति। परन्तु कथनं सरलमस्ति, एतत् वक्तुं शक्यते, एतत् सर्वेभ्यः वक्तव्यं नास्ति एव, एतत् केवलं मम कृते, मम बोधाय अस्ति इति स्मरणीयम्। आहत्य किमभवत्, तदेव अत्र अस्माकं विषयः आसीत् जीवन्मुक्तिः। इत्युक्ते सः जीवति, देहः अस्ति, देहः यदा पतिष्यति तदा पतिष्यति, परन्तु इदानीं जीवति। इदानीं जीवति चेत् सः दुःखेन आचरति वा, ओ अद्य बहु सम्यक् भोजनं प्राप्तं वा, अद्य किमपि प्राप्तं किमपि न प्राप्तं वा, भोजनाय प्रयत्नं करोति वा, किमपि न करोति। कोऽपि ददाति चेत् किञ्चित् स्वीकरोति, न चेत् किमस्ति किञ्चित् भिक्षाचरणं करोति। गत्वा नियमं कृतवान् अस्ति, द्वित्राणि गृहाणि गत्वा, अधिकाधिकं 7 गृहाणि गत्वा, 5 गृहाणि गत्वा, एकस्मिन् गृहे प्राप्तं चेत् अग्रे गमनस्य आवश्यकता नास्ति। द्वितीये गृहे न प्राप्तं चेत् तृतीयं गृहं, तत्रापि न प्राप्तं चेत् चतुर्थं, न प्राप्तं चेत् पञ्चमम्, अन्ततो गत्वा सप्तमगृहे अपि न प्राप्तं चेत् अद्य अवकाशः, कुत्र भोजनं, दिनम् एवमेव। एवं तेषां भोजनार्थमपि केवलं सामान्य प्रयासः, इत्युक्ते शरीरयात्रा निमित्तमेव, अन्यथा कार्यं नास्ति। तदपि तत्र अभिमानः नास्ति, एतदेव प्राप्तव्यम् इति नास्ति। सूपः प्राप्तः चेत् घृतमपि स्थापयतु इति आवश्यकं नास्ति। लवणमस्ति वा नास्ति वा इति बोधः नास्ति। केवलं शरीरस्य संरक्षणाय किञ्चित् उदरे प्राप्तव्यं, तदर्थमेव तस्य आयासः अस्ति। अतः सः आयासः कर्मबन्धनरूपकः न भवति, कर्मबन्धनरूपः न भवति। एतदेव तेषां कार्यमिति। अतः एवं चेत् देहं प्रति अभिमानः नास्ति इति उच्यते। अन्ततो गत्वा यदा देहः पतति तदा तस्मिन् समये एषा या मुक्तिः अस्ति, सा मुक्तिः इत्युक्ते विदेह विदेह अवस्था, विदेह मुक्ति, देहमपि गच्छति, पुनः देह प्राप्ति नास्ति। अतः जीवन मुक्तिः विदेह मुक्तिः इति, देहं विना। एवं अत्र वर्णनम् एषाया इदानीम् एतद्यत् वर्णनं क्रियते, एषा अवस्था जीवन मुक्त्यावस्था अस्ति। पश्यामः, देहाभिमाने गलिते, देहः देहाभिमानः, देहस्य अभिमानः देहाभिमानः, यदा देहाभिमानः गलितः तदा, सतिसप्तमी प्रयोगः अस्ति। अर्थात सतिसप्तमी यदा अपसारयामः, यदा देहाभिमानः गलितः तदा। देहाभिमानः कदा गलितः? विज्ञाते परमात्मनि, यदा परमात्मा विज्ञातः तदा। इदानीं द्वयोः वाक्ययोः अर्थं स्वीकरोतु। यदा परमात्मा विज्ञातः तदा देहाभिमानः गलितः, यदा देहाभिमानः गलितः तदा परमात्मा विज्ञातः। परस्परं द्वयोः सम्बन्धः अस्ति। यावत् कालपर्यन्तं देहाभिमानः गलितः न भवति, परमात्मनः प्राप्तिरपि नास्ति। यावत् कालपर्यन्तं परमात्मनः प्राप्तिः नास्ति, देहाभिमानः गलितः नास्ति। अतः परमात्म प्राप्ति पर्यन्तं देहाभिमान त्यागस्य प्रयासः करणीयः इति तात्पर्यम् अभवत्। यदा परमात्म प्राप्ति भवति पुनः देहाभिमानः न तिष्ठति, गच्छति एव।
अंततो गत्वा ज्ञानेन देहाभिमानः गलति आत्मज्ञानेन। अतः आत्मबोधेन परमात्मबोधेन अहम इति ब्रह्म परमात्मा यत् तत् अहम इति अहमपि तदेव इति बोधेन इत्युक्ते उपाधितः वैरागमनेन एव अयं बोधः प्राप्यते। अन्ततो गत्वा यदा देहं प्रति अभिमानः, इदानीं पश्यामः स्त्रीभावः अस्ति वा नास्ति? अस्ति। इत्युक्ते देहाभिमानः अस्ति। पुंभावः अस्ति वा नास्ति? अस्ति। इत्युक्ते देहाभिमानः अस्ति। कदाचित् अहं वदामि मयि देहाभिमानः नास्ति, परन्तु पुरतः कदा कश्चन आगच्छति चेत् कः आगतः? अमुकः आगतः। तदा अमुकः इति पुल्लिङ्गे चेत् पुंभावः अस्ति। न केवलं मयि, जगति सर्वेषु। एकवारं हम सम्यक् न स्मरामि, कदाचित् मीराबाई विषये अस्ति कस्यचित् महात्मनः एवं प्रसङ्गः अस्ति यत् दर्शनाय मेलनाय गन्तव्यमिति। तदानीं सा गतवती मेलनाय, परन्तु दर्शनं न प्राप्तं। तत्र पुनः एवम् अवगतं यत् स्त्री अस्ति, अहं न पश्यामि, स्त्रीमुखं न पश्यामि इति। तदा सा एकं पत्रं स्थापयित्वा गतवती। यावत् यावत् मम बोधः अस्ति एतस्मिन् जगति तु एकः एव पुरुषः अस्ति, अन्ये सर्वे तु स्त्रियः एव सन्ति इति। केवलं कृष्णः परमात्मा सः एव पुरुषः, अन्ये स्त्रियः एव। इत्युक्ते प्रकृतेः एव सर्वं रूपं। स्त्री वा पुरुषो वा, स्त्री चेदपि किमस्ति? माया इति स्त्रीरूपेण अस्ति, परन्तु अहम् इति ब्रह्म तत् चैतन्यम् एकमेव, तत्तु न स्त्री न च पुरुषः। तथैव यः कश्चन पुरुषः अस्ति तत्रापि प्रकृति एव पुंरूपेण अस्ति, पुरुषरूपेण अस्ति। अन्ततो गत्वा ब्रह्म परमात्मनि एव प्रकृति तिष्ठति। एवं पश्यति चेत् कः पुरुषः? परमात्मा एव, ब्रह्म एव। अन्यः कः पुरुषः? का स्त्री? इति नास्ति इति लिखित्वा गतवती। पठित्वा तस्य नेत्रे विस्फारिते अनन्तरं सः मेलनाय गतः। काचित् कथा अस्ति, श्रुतवान् अस्मि, सम्यक् न स्मरामि का इति। आहत्य देहाभिमानः अहम् इति चिन्तयामि, परन्तु पुरतः विद्यमानं यदस्ति तत्प्रति मम चिन्तनं कीदृशमस्ति सोऽपि विषयः भवति। अतः आहत्य सर्वथा देहाभिमानः यस्य गलितः भवति तदानीं परमात्म प्राप्ति भवति एव। यदा परमात्म प्राप्ति भवति तदा किंचित लेशमात्रमपि अस्ति चेत् तदपि गलितं भवति, सः अभिमानः अपि गतः भवति। अन्ततो गत्वा देहाभिमाने गलिते परमात्मनि प्राप्ते च विज्ञाते च इदानीम् अहमस्मि चेदपि, अहमस्मि चेत् किमहं पदार्थान् न पश्यामि? पश्यामि। चिन्तयतु, सर्वेपि स्वस्व स्थाने उपविश्य विचारयतु। देहः अस्ति, कोऽपि मेलनाय आगच्छति, सखी भवितुमर्हति, मित्रं भवितुमर्हति। पुत्रः आगत्य मातः मातः इति वक्तुं शक्नोति, पितः कार्यमस्ति इति वक्तुं शक्नोति। तत्र व्यवहारः अस्ति, परन्तु तस्मिन् व्यवहारे अपि मम बोधः अस्ति, मम तु स्थितिः अस्ति। अतः यदि पुत्रः आगतः माता इति वदति तदा पुत्रावच्छिन्नं चैतन्यं कर्तुं शक्यते। पुत्रः इति पुत्रवत् दृश्यते, परं किमस्ति? चैतन्यम् एव अस्ति। पतिः आगच्छति चेत् पत्यावच्छिन्नं चैतन्यं। सम्बन्धेषु पदार्थेषु किमपि प्राप्तं, किं प्राप्तम्? आम्रं प्राप्तम्, आम्ररसः प्राप्तः, आम्ररसावच्छिन्नं चैतन्यम्। अन्ततो गत्वा एकः एव रसः अस्ति, परमात्मा एव। किमपि दृष्टं, तदवच्छिन्नं चैतन्यं, तदवच्छिन्नं चैतन्यम्।
कूप्यावच्छिन्नं चैतन्यम् उपनेत्रावच्छिन्नं चैतन्यम् उपनेत्रं स्वीकरोति पश्यतु किमस्ति उपनेत्र उपनेत्रत्वेन दृश्यते परन्तु किमस्ति चैतन्यम् उपनेत्रावच्छिन्नं चैतन्यं दृष्टम् एवं दृष्टि भवति भवत्येव अतः यत्र यत्र मनः याति तस्मिन् समये मनः बाह्य पदार्थेषु अथवा अंतः चित्ते स्थिताः ये पदार्थाः स्मृति रूपाः ते यदा यदा तत्रैव गमनागमनं कुर्वन्ति मनसि ये पदार्थाः आगच्छन्ति ते अन्तः विद्यमानाः पदार्थाः वा बहिः विद्यमानाः पदार्थाः वा यत्र यत्र मनः याति मनः यत्र यत्र गच्छति मनः एव गच्छति अन्तः पदार्थं चिन्तयति चेदपि तत्र मनः एव चिन्तने रतः अस्ति बहिः चिन्तयति चेत् मनः एव चक्षुरिन्द्रियद्वारा मनः एव गच्छति स्वादेन्द्रियद्वारा मनः एव स्वादं प्राप्नोति श्रोत्रेन्द्रियद्वारा मनः एव शृणोति मनः यदि नास्ति तर्हि या कति शब्दाः कति जनाः किमपि किमपि वदन्ति सर्वदा आगच्छति एतत्तु किमस्ति यथा एकं टेप् रेकार्डर् स्थापयति चेत् सर्वं तत्र रेकार्ड् भवति खलु तत्र रेकार्ड् निमित्तं तस्य कृते विशिष्य यत् अस्ति इन्स्ट्रुमेंट इत्युक्ते हार्ड डिस्क स्थापितं चेत् रेकार्ड करोति अन्यथा रेकार्ड न करोति परन्तु टेप यदि स्थापितमस्ति सर्वम् आगच्छति खलु कैमरा द्वारा क्लिक करोतु परन्तु तस्मिन् यदि हार्ड डिस्क नास्ति अथवा पूर्वं यथा कैसेट्स् भवन्ति स्म कैसेट् नास्ति चेत् क्लिक करोति चेत् कैमरा पश्यति वा न कैमरा सर्वदा पश्यति परन्तु क्लिक भवितुं तत्र मनः नास्ति तदेव अस्ति हार्ड डिस्क अस्माकं सर्वेषां मनः नास्ति चेत् श्रोत्रेन्द्रियं तु सर्वदा सर्वदा कार्यं करोति परन्तु मनः नास्ति अतः न शृणोति एवं स्थितिः इत्युक्ते मनः एव सर्व पदार्थानां चिन्तनादि कर्ता एवं चेत् मनः यत्र यत्र गच्छति यत्र यत्र मनः याति वयं किं पश्यामः तदवच्छिन्नं चैतन्यं कश्चन सम्यक् वाक्यं वदति वाक्यं श्रुत्वा आनन्दः भवति सम्यक् वाक्यं चेत् तदानीं वस्तुतः किमस्ति वाक्यावच्छिन्नं चैतन्यं चैतन्यमेव वाक्यरूपेण आगच्छति अतः अवच्छिन्नं चैतन्यमेव केन अवच्छिन्नं वाक्येन वाक्यावच्छिन्नं चैतन्यं शब्दावच्छिन्नं चैतन्यं विचारः आगतः चेत् तदवच्छिन्नं चैतन्यम् अन्ततो गत्वा चैतन्यमात्रमेव तिष्ठति अतः सा वृत्तिः भवति ब्रह्माकारा वृत्तिः अन्ततो गत्वा ब्रह्माकारा वृत्तिरपि लयं प्राप्नोति तदा निर्विकल्पकावस्था इति अतः यत्र यत्र मनः याति तत्र तत्र समाधया किमपि दृष्टं चेत् इति अभ्यासः एवं प्रकारेण यदा भवति तदा तस्य समाधिनिमित्तं प्रयासस्य आवश्यकता न भवति यदा यत्र यस्मिन्नपि स्थाने उपविष्टः अस्ति अथवा गच्छन् अस्ति तदा केवलं देहादीनां गमनागमनम् अस्ति सः तु वास्तविकतया तु एतत् यत् चिन्तयति तदेव तस्य तत्स्वरूपावस्थानम् अर्थात् ब्रह्मावस्थानं ब्रह्मस्थितिः इति अतः यस्य एवं स्थितिः अस्ति सः एव उच्यते ब्रह्मनिष्ठः एवं प्रयासेन भवन्तः सर्वेपि ब्रह्मनिष्ठाः भवन्तु ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांति
हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद धन्यवाद स्वामी। स्वामी। धन्यवाद स्वामी जी। ओम। स्वामी जी, अस्ति भाति भेदम हाँ, सत्यम्। अस्ति भाति प्रियं रूपम नाम चेत्यं शपंचकम आद्यत्रयं ब्रह्म रूपम जगत रूपम ततोऽद्वयम्। पंच वस्तूनि पंच अंशाः दृष्टा। उदाहरणं यथा एतदेकं वस्तु अस्ति अस्माकं पुरतः। किमस्ति? माला। दृश्यते वा? दृश्यते? माला। माला माला इति बोधः अभवत्, ज्ञानम् अभवत्। अयं बोधः अस्ति भाति। अयं बोधः अस्ति भाति इत्युक्ते किमपि दृष्टं तस्य ज्ञानम् अभवत्, तद् भातम्। भातम् इत्युक्ते भानम् अभवत् इति। भानं कदा भवति? इदानीं माला अस्ति? नास्ति, यतोहि न भाति। अस्ति चेत् भाति। अस्ति चेत् भाति। तो माला अस्ति, माला भाति। माला अस्ति, माला भाति। माला प्रियापि अस्ति, आनन्ददायिनी अस्ति। ह्यः अहम् आगच्छन् आसम् उज्जयिनीं प्रति। अतः उज्जयिनी डायरेक्ट् फ्लैट् नास्ति, उज्जयिनी फ्लैट् नास्ति, इन्दोरम् आगन्तव्यं भवति। अहं देहरादून्तः देहली, देहलीतः इन्दोरं। देहल्यां यदा अहं परिवर्तयामि स्म बोर्डिंग समये, एका भगिनी तत्र सर् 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 इति कृत्वा आहूतवती। अनन्तरम् एकं वाक्यम् उक्तवती, भवतः रुद्राक्षमाला बहु उत्तमा अस्ति, कुतः एतत् आनीतम्? हरिद्वारम्। अहं हरिद्वारम् इति उक्तवान्, तत्र लभ्यते, परन्तु अहमपि न स्मरामि पर्टिक्युलर् एषा माला कुतः इति प्राप्ता आसीत्, परन्तु तस्मिन् समये उक्तमेव। तात्पर्यं किम्? वस्तु अस्ति, वस्तु भाति, वस्तु प्रियम्। माला याः प्रियता। अत्र माला इति वस्तु एतस्मिन् यत् प्रियत्वम् अस्ति, केवलं मालायां प्रियत्वम् अस्ति, रुद्राक्षमालायां प्रियत्वम् अस्ति इति नास्ति। प्रियत्वम् अन्य पदार्थेषु अपि अस्ति। प्रियत्वम् अन्य पदार्थेषु अपि अस्ति। अर्थात् प्रियत्वं सर्वदा लभ्यते, प्रियत्वं सर्वत्र लभ्यते, केवलं माला न। अस्माकं पुरतः उदाहरणं, यदि भवत्याः हस्ते पुष्पम् अस्ति चेत् पुष्पमपि प्रियम्, पुष्पेपि प्रियत्वम् अस्ति। इत्युक्ते जगतः सर्वपदार्थेषु अन्वेषणं कुर्मः चेत् सर्वत्र प्रियत्वम् अस्ति, प्रियत्वस्य अभावः नास्ति। सर्वकाले अस्ति, पूर्वमपि आसीत्, इदानीमपि अस्ति, अग्रे अपि भविष्यति। अतः कस्मिन्नपि काले अभावः नास्ति। एकम् सर्वपदार्थेषु अस्ति, अर्थात् कस्मिंश्चित् पदार्थे नास्ति इति नास्ति, सर्वपदार्थेषु अस्ति। अतः सर्वपदार्थेषु तस्य अभावः नास्ति। पदार्थः इत्युक्ते पञ्चतत्त्वनिर्मितमेव भवति खलु, परन्तु पञ्चतत्त्वनिर्मितेषु पदार्थेषु
बहुविनि रूपाणि बहुविधरूपम् अस्ति। बहुविधरूपम् अस्ति चेत् प्रतिरूपं प्रियत्वम् अस्ति। अतः पुष्पेषु पाटलमपि प्रियं पद्ममपि प्रियम्। किमपि पुष्पं भवतु, गन्धि सुगन्धि अस्ति, गन्धः अस्ति चेदपि प्रियं, नास्ति चेदपि प्रियम्। अतः प्रियत्वं प्रियता सर्वत्र अस्ति। एतद् यत् सर्वत्र अस्ति, यस्य कदापि कस्मिन्नपि काले कस्मिन्नपि रूपे अभावः नास्ति, तदेव ब्रह्म अस्ति। यस्य अभावः अस्ति तद् ब्रह्म भवितुं नार्हति। इदानीम् अभाव विषये चिन्तयामः। यत् पाटलं पाटलपुष्पं प्रियमस्ति, तत् पाटलपुष्पं सर्वदा अस्ति। दिनद्वयात् पूर्वम् आसीत् न आसीत्, इदानीम् अस्ति, दिनद्वयस्य अनन्तरं भविष्यति न भविष्यति। अतः पाटलपुष्पं तत् यस्मिन् प्रियता इति दृष्टं तत् पाटलपुष्पं नित्यं नास्ति, परन्तु प्रियता नित्यमस्ति। पुष्पं समाप्तं चेत् प्रियता न समाप्ता। प्रियता तु अन्यत्रपि लभ्यते। यदि प्रियता समाप्ता चेत् अन्यत्र लभ्यते न लभ्यते। यत् पुष्पं समाप्तं तदेव पुष्पं भवति। सप्ताहानन्तरं पुनः तस्मिन् वृक्षे द्रष्टुं शक्नोति। गुलाब वृक्षे पाटल वृक्षे यत् पुष्पम् इदानीं दृष्टम्, एतदेव पुष्पं 10 दिनात् पूर्वं 10 दिनेभ्यः पूर्वं तत्र तस्मिन् पाटल वृक्षे आसीत् वा न आसीत्। 10 दिनानन्तरं तदेव पुष्पं भविष्यति वा न भविष्यति, अन्यत् पुष्पं भविष्यति। अतः तदेव पुष्पं नास्ति, तदेव यत् पुष्पं नास्ति इत्युक्ते तत् पुष्पं समाप्तं। परन्तु प्रियता, यदि प्रियता समाप्ता चेत् प्रियता न भविष्यति। प्रियता अन्यत्र विद्यमाना अस्ति। अतः प्रियता एव सत्यं नित्यं। यत् सत्यं नित्यं यस्य समाप्तिः सर्वपदार्थेषु सर्वकालेषु सर्वत्र सर्वदा न संभवति, तदेव ब्रह्म चैतन्यम्। प्रियता पुनः तस्य एव यथा पाटल पुष्पमस्ति, एतस्य पाटलपुष्पस्य अस्तित्वम्। पाटलपुष्पम् अस्ति, पाटलपुष्पम् अस्ति इति अस्तित्वम्। पाटलपुष्पं स्वीकृत्य एकमेकं पर्णं निष्कासयामः, तदानीं पुष्पं न तिष्ठति, पुष्पस्य पर्णानि तिष्ठन्ति। अतः पुष्पपर्णम् अस्ति, पुष्पं नास्ति, पुष्पपर्णम् अस्ति। अतः अस्तित्वं निरन्तरं भवति। पदार्थः कदाचित् रूप परिवर्तनं प्राप्नोति, भिन्नरूपेण भवति। यथा क्षीरमस्ति, अस्ति खलु, एतदेव क्षीरं दधि स्थापयामः तदा क्षीरं भविष्यति, क्षीरं न भविष्यति, परन्तु दधि अस्ति। अतः अस्तित्वं तस्य कंटिन्यू अस्ति। दधि मथनं कुर्मः, तत्र नवनीतं प्राप्यते, दधि नास्ति, नवनीतम् अस्ति, नवनीतम् अस्ति। नवनीतम् उष्णं कुर्मः, घृतं भविष्यति, घृतम् अस्ति। एवमेव अस्तित्वं सर्वदा। पदार्थः यद्यपि समाप्तः भवति इत्युक्ते रूपान्तरं भवति, अन्य रूपं प्राप्नोति। एतदेव रूपम् इत्युक्ते तदेव रूपम् अन्ततो गत्वा पृथिवीं प्राप्नोति। पुनः पृथ्वीतः पुनरुत्पद्यते, पुनः भिन्नरूपेण आगच्छति, परन्तु तत्र तस्य अस्तित्वं निरन्तरम्। पृथ्वीतः तदा एव उत्पद्यते यदा बीजे बीजमस्ति चेत् उत्पद्यते, बीजे बीजत्वम् अस्ति चेत् उत्पद्यते, न चेत् न उत्पद्यते। अतः बीजत्वं यदस्ति तदेव तत् उच्यते अस्ति इति अस्तित्वं। मूलं कदापि नास्ति इति न भवति। अतः तद् नित्यमस्ति, सर्वत्र अस्ति, सर्वपदार्थेषु अस्ति। अतः यत् नित्यं
सर्वत्र सर्वरूपेण सर्वपदार्थेषु तदेव सत्। अतः सत् रूपं परमात्मा एव। तथैव चित् ज्ञानं पुष्पम् इति पुष्पस्य बोधः अभवत्। पुष्पं त्रोटितं पर्णानि इति पुष्पपर्णानि पुष्पदलम् इति पुष्पदलस्य बोधः। तदेव पुष्पं स्वीकृत्य शुष्कीकृतम् अनन्तरं किञ्चित् तत्र मधुरं स्थापयित्वा गुलकन्दकृतम्। अतः इदानीं पुष्पम् इति नास्ति, किमस्ति, गुलकन्दमस्ति। अतः गुलकन्दस्य ज्ञानं, तस्मात् पूर्वं पर्णस्य ज्ञानं, तस्मात् पूर्वं पुष्पस्य ज्ञानं निरन्तरमस्ति। वस्तु किमपि भवतु, यथा रूपं प्राप्नोतु, तत्तु विकारः, परन्तु मूलं किमस्ति, तस्य बोधः ज्ञानं निरन्तरमस्ति। अतः यत् निरन्तरमस्ति तदेव परमात्मरूपं, तदेव सत्। अतः सत् इति अस्तित्वं, चित् इति ज्ञानं, बोधः, प्रियम् इति प्रियता, उपयोगिता। एतत्त्रयं सर्वदा सर्वत्र सर्वपदार्थेषु भवत्येव, न समाप्ते, तस्य कुत्रापि समाप्ति नास्ति। तदेव अस्ति ब्रह्मरूपता। अतः एतत्त्रयं ब्रह्मरूपम्। यत् नश्यते परिवर्त्यते, इदानीम् अस्ति अनन्तरं नास्ति, पूर्वं नासीत्, तत्सर्वं किमस्ति, जगत् रूपम्। अतः अस्ति भाति प्रियं रूपम् इति आद्यत्रयम्। नाम च रूपं च इति अस्ति भाति प्रियम् इति आद्यत्रयम्। नाम च रूपं च इति ततः द्वयम्। ततः द्वयम् इति जगद्रूपम्, एतत्त्रयमिति ब्रह्मरूपम्। अतः अस्ति भाति इति श्लोकस्य अयं स्वाभाविकः अर्थः। उदाहरणैः अस्माभिः अवगन्तुं शक्यते। अवगतं वा? आम् स्वामीजी, धन्यवादः, अवगतं, धन्यवादः। तर्हि मिलामः। धन्यवादः स्वामीजी। ओम ओम धन्यवादः स्वामिने। ओम प्रणमामि स्वामिन्। ओम ओम नारायण।